अनन्तवासुदेवाय पद्माय महापद्माय पुलिकाय कपटाय नमः। ओम नमः नमः गन्धरसमनः वनस्पतिभ्यः धूपं प्रतिगृहतं नमः। धूपं धूपं समर्पयामि। धूपार्थे वासं नमः। दीपं ज्योतिपरं नमः। दीपं ज्योति जनार्दन। ओम दीपं समर्पयामि सर्वदेवेभ्यः नमः। दीपं समर्पयामि। दीपार्थे धारं मातृमनिं सुधां नमः। ओम ईक्षण दीक्षणश्चैव तारणम् अवगुण्ठनं गुण्ठनं द्रव्यते प्रदेशः। ओम नमः। ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो धीमहि धियो न प्रचोदयात्। ओम गायत्री सरस्वती तथा धर्मनैवेद्यं स्वाहा। ओम प्राणाय स्वाहा। ओम अपानाय स्वाहा। ओम दानाय स्वाहा। उदनाय स्वाहा। समानाय स्वाहा। मुखवाससम् अमृतं दानसे स्वाहा। ओम नमः मूर्धाज्येष्ठास्मात्मन नमः। सर्वे भ्रमण्डलदेवताय तथा विभागनैवेद्यं स्वाहा। ओम चन्द्रमलविश्लेषणाय नैवेद्यं स्वाहा। नैवेद्यार्थे जलधारं माचमनं सुधा नमः। ओम नमः। ओम भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम विद्यादात्री मा सरस्वती देवी तथा विभागनैवेद्यं स्वाहा। ओम प्राणाय स्वाहा। ओम अपानाय स्वाहा। ओम दानाय स्वाहा। उदनाय स्वाहा। समानाय स्वाहा। मुखवासमृतं विधानोऽसि स्वाहा। चन्द्रमलविश्लेषणाय नैवेद्यं स्वाहा। नैवेद्यार्थे माचमनं सुधा नमः। ओम नैवेद्यार्थे माचमनं सुधा नमः। ओम भूः स्वाहा इदं भूः। ओम भुवः स्वाहा इदं भुवः। ओम स्वाहा स्वाहा इदं स्वाहा। ओम भूर्भुवः स्वाहा इदं भूर्भुवः। ओम नमः उग्रमहावीरंशाय नमः वासुदेवाय नमः। रक्षार्थे स्वाहा नमः। ओम नमः तथा विभागं तेष्म नमः। ओम ब्रह्मणे स्वाहा नमः ब्रह्मणे दाः नमो नारायणाय स्वाहा नमो नारायणाय। ओम विष्णवे स्वाहा विष्णवे। ओम विराट विष्णवे स्वाहा विराट विष्णवे। ओम नमः वासना वासुदेवस्य वासित भुवनत्रयं सर्वभूत निवासिनं वासुदेव नमस्तुते। नमो भगवते वासुदेवाय स्वाहा।